तदुपरि अपि बादरायणः संभवात् इति 25तमं सूत्रं वर्तते। अस्य अथर्वशिरसि श्रूयते ते देवा रुद्रं ध्यायन्ति इति विषयः। विषयो विषयश्चैव इह परमेश्वरोपासने देवानाम् अधिकारः संभवति न वा इति संशयः। यतो हि पूर्वोत्तरे सूत्रे मनुष्याधिकारत्वात् इति लिखितम्। अस्मिन् इह परमेश्वरोपासने देवानाम् अधिकारः संभवति न वा इति संशयः। तं देवा रुद्रं ध्यायन्ति अथर्वशिरसि वाक्यं वर्तते देवाः तं रुद्रम् एवं लक्षणं रुद्रं ध्यायन्ति। तो परमेश्वरोपासने देवानाम् अधिकारः वर्तते न वा इति संशयः न संभवति इति पूर्वपक्षः। अर्थी समर्थो विद्वान् शास्त्रेण अपर्युदस्तो हि वैदिके कर्मणि अधिकारी न च तेषां सामर्थ्यमस्ति। तो उपासना भवति। ये सन्ति किं शिवं मणिजी निर्गतः हो? अस्मि अस्मि स्वामीचरण। तो उपासना कर्मांग उपासना ये यत्र अर्थी फलार्थी समर्थी अनुष्ठानादौ समर्थः विद्वान् शास्त्राणि विद्वान् शास्त्रेण अपर्युदस्तः। शास्त्रेण ये अपर्युदस्तः कृषकाण क्लीब खंजादयः नपुंसकाः ये कर्मसु अनधिकृताः अनुविनीता व्रात्याः येषां कर्मसु अधिकारः न भवति ते भवन्ति शास्त्रेण अपर्युदस्तः। तादृशः एव वैदिके कर्मणि अधिकारी। तो तत्र देवास्तु तादृशाः न भवन्ति। अर्थित्वं नाम देवलोकप्राप्त्यर्थं येषाम् अधिकारः कथं स्यात्? वे तु पूर्वं देवत्वं प्राप्ताः। सामर्थ्येऽपि येषां करपादादि उपासनायाः कृते निरुद्ध चित्त किं चित्तवृत्ता कस्य एव उपासनादिभिः चित्तवृत्तयः निशात्यन्ते एकाग्रता चित्तैकाग्र्यं सम्पाद्य देवता पूर्वमेव उपकृता एव भवन्ति। ततः विजन्मना एव प्रतिभात वेदार्थाः उपनयन गुरुकुलवास और अध्ययनादि नियमा अनपेक्षेणैव वेदार्थाः येषां कृते स्फुटं भवति। तो विद्वान् शास्त्रेण विद्वान् इति पदे सति अपि शास्त्रेण देवादयः अपर्युदस्ताः ते वीर न च तेषां सामर्थ्यमस्ति विग्रहाभावात्। देवतानां विग्रहाभावात् सामर्थ्यं नास्ति। देवतानां विग्रहवन्तो हि अत्र उपासना इति पदेन कर्म इति अनेन कर्मांग उपासनाया यथा संध्योपासना भवति। संध्योपासना ज्योतिष्टोमस्य कश्चित् कर्म विशेषः भवति। ये लोकरूढ्या स्मार्तानां पक्षे संध्यामुपासीत अर्हः संध्यामुपासीत तत् ज्योतिष्टोमे उपासना नाम कश्चित् यज्ञस्य इति कृत्यं भवति। तादृश्य यतो हि देवतानां कर्मसु अधिकारः नास्ति अतएव उपासनास्वपि भङ्ग्या अधिकारः नास्ति। स्तुतिध्यानादिषु कर्मसु असमर्थाः इन्द्रो वित्राय वज्रमुदयच्छत इत्यादीनां प्रामाण्यात् तेषां विग्रहवत्वम् इति चेत् न विध्येकवाक्यतापन्नानाम् अन्यत्र। इन्द्रो मायावी पुरुरूपीयते। यजमानमूर्तिमपि इन्द्रः मायया गृह्णातुं शक्नोति किन्तु तेन रूपेण सामर्थ्य अर्थित्व और वैदुष्यं शास्त्रवेतृत्वम् और अन्यत् किं भवति शास्त्रेण अपर्युदस्तत्वम् इत्यादि अधिकारः न सिद्ध्यति। कश्चित् मायिकं रूपं निर्माय तेन अनुष्ठानादिकं कुर्यात् चेत् तस्य फलं न भविष्यति। भविष्यति वा? क्यों जी ये रामचंद्र महाभागा? आचार्य तत्र संकल्पेन कर्मफलं जायते तर्हि संकल्पाधीना आत्मसृष्टिरपि तत्र कर्मणि युज्यते एव तत्र नास्ति विचिकित्सा। अतः हि संकल्पपूर्वकं कर्मणि दीक्षिता भवितुम् इच्छति चेत् स्वरूपं परिधाय कर्म कर्तुं शक्नोति।
अग्रे भवतामेव नहीं प्रामाण्यम्। नहीं तत्र अस्माभिः तु शास्त्रे यत् लिखितं तदैव समर्थ्यते। शास्त्रे तु लिखितं देवादीनां कर्मसु उपासनायाम् अधिकारः नास्ति। उपर्युक्तासु उपासनासु अग्रे च वक्ष्यमाणासु उपासनासु अधिकारः नास्ति। निरवयवत्वात् स्तुतिध्यानादिषु कर्मसु समर्थाः। एव तो तत्र अत्र वादिना कश्चित् अत्र प्रत्यवस्थितः इन्द्रोवृत्ताय वज्रम् उदयच्छत्। उदयच्छत् इति पाणिग्रहण विसर्गादि कार्यं हस्तस्य भवति, हस्तयोर्भवति। सत्यं सावयवत्वम् अपि इन्द्रस्य स्यात् सङ्कल्पेन योगिनां व्यूहनिर्माणं भवति। सत्यं नारदः इदानीं द्वारकायां प्राप्तः, तदानीं स तु अवलोकयति यत् भगवान् कृष्णः क्वचित् एकेन रूपेण सहधर्मिण्या सह यज्ञादिकं करोति, क्वचित् शासनं करोति, क्वचित् नृत्यगीतवादित्रादिषु प्रसक्तः, क्वचित् पूजा अर्चनादिकं करोति। भगवतः श्रीकृष्णस्य सर्वस्वरूपं बभौ सर्वरूपधारिणः तेन तेन रूपेण तत्तत् कृत्यं सम्पाद्यते। तत्रापि भवति वैशिष्ट्यं। तत्र किं विशेषः यत् कृष्णस्तु भगवान् स्वयम्। एते चांशकला पुंसा कृष्णस्तु भगवान् स्वयम् इति उक्त्या भगवतः कृष्णस्य एवं सम्भवति। इन्द्रादीनामपि तत् सामर्थ्यं भवति न वा? तु तेन इन्द्रादीनामपि मायिकं कायं निर्माय यथा तत्र किम् अहल्यायै जारः इत्यादि तत्र अहल्या इत्यादीनां इत्यादि प्रसंगे इंद्रस्य गौतमादि रूपधारणं प्रसिद्धं पुराणादिषु। तच्च तादृशं विग्रहवत्वं स्यात् चेत् तेनापि विग्रहेण कार्यं न सिद्ध्यते। तेनैव अर्थित्वस्य अधिकारः न जायते। विग्रहाभावात् निरवयवत्वात् तेषां कर्मसु अधिकारः नास्ति। अत्र कर्म उपासना समुच्चय पक्षं पुरस्कृत्य श्रीकण्ठाचार्येण भाष्यं प्रणीतम्। सदभावेपि तेषाम् अर्थित्वं नास्ति परमेश्वरं प्रति। तेषां परमेश्वरस्य पदस्य एकत्वात्। तो ये तेन उपासनायाः कृते उपास्योपासक भेदाग्रह अवश्यमेव स्यात्। तो तत्र परमेश्वरस्य उपास्तोऽपि अधिकारः नास्ति, निरवयवत्वात् उपासनायाम् अधिकारः नास्ति और तेषां न सम्भवति। और तत्र सर्वादौ किं भवति अर्थित्वपक्षः अपि देवानां पक्षे ये पूर्व पक्ष एव चलति। अर्थित्व विषये अपि देवानाम् अधिकारे वैकल्यं वर्तते। सामर्थ्य पक्षेपि तत्र वैकल्यं वर्तते। देवाः वै स्वर्गं लोकमगमं ते देवा रुद्रमपृच्छन् को भवान् इति श्रुत्या स्वर्ग एव लोको रुद्रस्य परब्रह्मणः पदम् अवगम्यते। स एव देवानां मुक्तस्यापि स्वराज्यम् एव प्राप्यतया अवगम्यते आप्नोति स्वराज्यम्। तो वैदुष्यम अच्छा तो तत्र आपनोति स्वराज्यं देवभावं प्राप्तः स्वराज्यं प्राप्त एव अर्थित्वं किञ्चित् अतिरिक्तम् अर्थित्वं नावशिष्यते। सामर्थ्यपक्षेऽपि दौर्बल्यम्, अर्थित्वपक्षेऽपि दौर्बल्यं, वैदुष्यपक्षेऽपि वैदुष्यमपि तेषां नास्ति। उपनयन संस्कार पूर्वकस्य वेदाध्ययनस्य अभावेन तेषां वेदांत विचार असंभवात् ब्रह्मबोधानुपपत्तेः। एतावता पूर्वपक्षः। अत एव तेषां शास्त्रपर्युदासश्च तस्मात् देवानां नास्ति ब्रह्मोपासने अधिकारः। शास्त्रपर्युदास्यत्वं शास्त्रे अनधिकार्यत्वात् तेषां ब्रह्मोपासने अधिकारः नास्ति इति पूर्वपक्षः। सिद्धान्तस्तु ब्रह्मोपासने देवानाम् अपि अधिकारोऽस्ति। कुतः? तेषाम् अर्थित्वसम्भवात् न च परमेश्वरस्य अर्थित्वं भवति। देवानां
ब्रह्मादेवानां पदवी देवानां पदवी ऋषिर्विप्राणां शेनो गृध्राणां पवित्रं मध्येदिरेभन् अनेन मंत्रेण देवानाम् अपि पदवी देवादयः अपि स्वात्मा भेदेन ब्रह्मा ब्रह्मा ब्रह्म ब्रह्म ब्रह्मावगतिम् इच्छन्ति। तस्य पुरा उपनिषत्सु वर्तते इन्द्रः ब्रह्मचर्यं मध्युवास अध्युवास प्रजापतेः सकाशं गत्वा इन्द्रः वैरोचनश्च ब्रह्मचर्यं मध्युवास अर्थात गुरुकुल तत्र प्रजापतिना तत्र वेदांत विचार पूर्वकं ब्रह्म ब्रह्म ब्रह्मा ब्रह्मावबोधे ब्रह्म ब्रह्म ब्रह्मज्ञानं देवानां कृते इन्द्रस्य कृते प्रदत्तम्। तो अर्थित्वमपि अर्थित्वसम्भवात् कुतः तेषाम् अर्थित्वसम्भवः? ब्रह्मोपासने देवतानामपि अधिकारः अस्ति, भवतु अधिकारः, सामर्थ्यम् अपि स्यात्। तो अर्थित्वं कुतः सम्भवति? न च परमेश्वरस्य देवानां पदं समानं यतः सामान्यमेव सुखवाचकोऽपि स्वर्गशब्दः प्रकरणादिना विशेषम् अभिधत्ते। यथा ईश्वरशब्दः स्वामिमात्रवाचकः प्रकरणवशात् उपादेय उपेयात् ईश्वरं जैव योगक्षेमार्थ सिद्धे इत्यादिषु जनपदाति अधिपति मात्रवाची राजविषयः। तत्र ईश्वर इति सामान्यात् शासन शासकादि विषये राजा वा स्यात्, तत्रापि ईश्वर इति पदं प्रयुज्यते। तो ब्रह्मणः प्रकरणे पुनरयं निर्दिशय ऐश्वर्यवाची तद्विषयो भवति। तथा सुख निर्तिशय नाम ब्रह्म व्यतिरिक्तस्य ब्रह्मणः ऐश्वर्यं स ऐश्वर्य हिरण्यगर्भस्य ऐश्वर्यं सर्वान् मनुष्याणाम् आनन्दम् आरभ्य प्रजापतेः आनंद पर्यन्तानां तस्मिन् समावेशः जायते। तो ब्रह्मणः प्रकरणे पुनरयं निर्दिशय ऐश्वर्यवाची तद्विषयो भवति। तथा सुखमात्रवाचकः स्वर्गशब्दः प्रकरणेन प्रमाणान्तरोपपत्त्या च देवानां पदं क्षयिष्णुः। ये द्विप्रकाराः भवन्ति देवाः। आजान देवता ये कर्म देवता तेषां क्षीणे तेषां यावत् तेषां कर्मफलं वर्तते तावदेव तेषां देवत्वम्, अन्यथा ते तु पुनः देवकोट्या ते हीयन्ते। विष्णुत्वसातिशयत्वादिक दोषकलुषितं स्वल्प सुखम अभिधत्ते। अर्थात येषां सुखम अर्थात यत् अर्थित्वम् येषां भवति तच्च स्वल्प सुखस्य कृते भवति। परब्रह्मणः शिवस्य पदं तु निर्तिशय सुखरूपम् अनावृत्ति लक्षणम् एव ब्रूते। बॉबी जी सन्ति गतः वा निर्गतः? जी जी स्वामी जी। महिम्न स्तोत्रं स्मर्यते भवता? न हि स्वात्मारामं विषय मृगतृष्णा भ्रमयति जी। यदृद्धिं सुत्रामणः भरत परमोच्चैरभिसति मदश्चक्रे बाणा परिजन विधेयस्त्रिभुवना। न तच्चित्रं तस्मिन् वरिवसि तदि त्वच्चक्रे न कस्याप्युन्नत्यै भवति शीर्षस्त्वय्यवन्। नहीं, अत्र न हि स्वात्मारामं विषय मृगतृष्णा भ्रमयति। विषय मृगतृष्णायां तृष्णया भ्रामितः देवताः स्वात्मविश्रान्तिं न प्राप्नुवन्ति। ते स्वव्यतिरिक्ते तेषां परमप्रेमास्पदत्वं प्रत्यगात्मव्यतिरिक्ते विषये भवति। अतएव ते तेषां सुखस्वरूपम् अनावृत्तम्। अतः सातिशयत्वादि दोषः। आदि इति पदेन किंचित कत्वं कदाचित कत्वं सातिशयत्वम् इत्यादि दोष दुष्ट दुःख पदवर्तिनां निर्दिशय सुखं ब्रह्म पदं प्रत्यर्थित्वं संभवत्येव। यतो हि देवतानां सुखं तत्र आजानदेव कार्मदेव इत्यादि केश तत्र सातिशयत्वात् येषां निरतिशय सुखस्य स्वभावतः निसर्गतः एव देवतानां तस्य लीलविहिषा वर्तते। शक्त्यातिशयः स्वप्रतिभात् वेदार्थत्वात् पूर्वाधीत वेद विस्मरणाभावाद् वा तेषां वैदुष्यं च संभवति। अत्र वैदुष्यं देवानां नास्ति, यतो हि देवताः
गुरुकुलवासेन तत्र अक्षर प्रत्यक्षर उच्चारण उपनयन परंपरातः वेदं नाधिगतवन्तः। अतएव वेदज्ञान पद अक्षरज्ञानाभावे पदार्थज्ञानाभावे तात्पर्यज्ञाने अनधिकृताः देवताः। अतएव एतेषाम् उपास्तौ अधिकारः नास्ति। तद्निराकृतं विशुद्ध सत्व प्रधानत्वाद् देवानां जन्मना एव प्रतिभात वेदार्थः भवति। अतएव वैदुष्याभावात् येषाम् अधिकारे वैकल्यं न वक्तव्यम्। शक्त्यतिशयतः स्वयं भातवेदार्थत्वात् जन्मना स्वयं भातवेदार्थः जन्मना एव प्रतिभातवेदार्थत्वात् पूर्वाधीत वेद विस्मरणाभावात्। यतो हि देवयोनिं सतु वेदान अनधीत्य और सत्कर्मान् अनुष्ठाय एव देवयोनौ प्राप्ति देवयोनिं प्राप्तः। तो तत्र मनुष्ययोनौ तेन यत्किमपि श्रुतम् अधीतं तेभ्यः न विस्मर्यते। पूर्वाधीत वेद विस्मरणाभावात् तेषां वैदुष्यं च सम्भवति। अतः मय्यं वक्तव्यं यत् देवाः न विद्वांसः वैदुष्याभावात् तेषाम् अधिकारे वैकल्यम्। शास्त्रस्य साधारण्येन उपासना विधायकत्वाद् अधिकारस्य दुर्निवारत्वेन दूरतः तस्य तत्पर्युदासः। शास्त्रस्य साधारण्येन उपासना विधायकत्वात्, ये उपासना परः शास्त्रः मंत्र ब्राह्मण आरण्यकादौ उपासना विधानम् उपासना रहस्यं वर्तते। तो शास्त्र साधारण्येन उपासना तत्र समावर्तनानन्तरं गृहस्थे अग्न्याधानं तदनन्तरं भवति श्रौत संस्काराः भवन्ति। तदनन्तरम् औपनिषत् संस्कार सम्पन्नस्य यद्वा तत्र महाव्रतधारिणः पंचाशत्तमे वर्षे तदनन्तरं भवति उपास्तौ अधिकारः। तो साधारण्येन उपासना विधायकत्वाद् अधिकारस्य दुर्निवारत्वेन तत्र देवानाम् अधिकारः नास्ति इति न वक्तव्यं। न दूरतः तत् पर्युदासः, अधिकारस्य पर्युदासः तत्र कथमपि न शक्यते। तेषाम् अर्थवाद प्रामाण्यात् विग्रहवत्वेन सामर्थ्यं जास्ति। चलो साधु तत्र अर्थित्वं वा स्यात् और सामर्थ्यं किन्तु नास्ति। तेषाम् अर्थवाद अप्रामाण्यात् विग्रहवत्वेन अर्थवादस्य तत्र अर्थवादः यत् प्रोक्तं तत्तु न प्रमाणीक्रियते। विग्रहवत्वेन च सामर्थ्यं जास्ति। सावयवत्वं देवताः तत्र भवन्ति इन्द्रो मायावी पुरुरूपयीयते। तो इन्द्रप्रभृतयः योगिनां कायव्यूह निर्माणादिवत् शरीरं सावयवत्वं विग्रहवत्वम् अपि आसादितुं शक्नुवन्ति। आदित्यो यूपः अग्निर्हिमस्य भेषजम् इत्यादीनां गुणवादानुवादानां स्वार्थे तात्पर्याभावेपि इन्द्रो वृत्राय वज्रम् उदयच्छत। तो तत्र अग्निर्हिमस्य भेषजम् अत्र गुणानुवादः वर्तते। तो अस्य कश्चित् स्वार्थे अस्य तात्पर्यः नास्ति। आदित्यो यूपः अस्यापि आदित्यो यूपः अग्निर्हिमस्य भेषजम् इत्यादीनां गुणवादानुवादानां गुणवादस्य अनुवादपरत्वात् स्वार्थे तात्पर्याभावात् अग्निर्हिमस्य भेषजम् इति अनुवादः अस्ति वा स्वामीचरण? गुणवादस्य अनुवादः अग्नेर्हिमस्य भेषजम् हिमस्य चिकित्सा तत्र हिमशैत्यादीनां निराकरणाय अग्निः सेव्यते। अतएव अग्निर्हिमस्य भेषजम् तत्र अग्नेः हिमजन्य शैत्यादि निवारणार्थ निवारकत्व गुणानाम् अनुवादः अत्र वर्तते। आदित्यो यूपः तत्रापि गुणवादानुवादः, गुणवादस्य अनुवादः। तत्र स्वार्थे तात्पर्याभावेपि
तत्र स्वार्थे आदित्यो यूपः तत्र आदित्ये अस्य तात्पर्यं नास्ति। आदित्ये अग्नेरपि तद् केवलं गुणानाम् एव अनुवादः वर्तते। ये स्थूलदृष्ट्या तत्र गुणानाम् अनुवादः वर्तते और अग्नेः स्तवने वा अग्नेः गुणानुवर्णने वा आदित्यस्य गुणानुवर्णने वा अस्य स्वार्थे तात्पर्यः नास्ति नाम। एवं सति अपि इन्द्रो वृत्राय वज्रमुदयच्छत् इति अर्थवादानां विरोधस्य प्रमाणान्तर प्राप्तेश्च अभावेन स्वार्थे तात्पर्य संभवात्। आदित्यो यूप अग्निर्वस्य वेषि येषां स्वार्थे तात्पर्यं नास्ति, किन्तु इन्द्रो वृत्राय वज्रमुदयच्छत् इति अर्थवादानां विरोधस्य मानांतर प्राप्तेश्च अभावेन स्वार्थे तात्पर्यं संभवति। ये इंद्रो वृताय वज्र मुदयच्छन् इति पूर्वपक्षेन अत्र उदाहरणं। तस्मात् ब्रह्म विद्यायाम् अधिकारिणो देवाः। शोभनं यत्र भवता किमपि स्पष्टीकार्यम्? रामचंद्र महोदय। सम्यक् अस्ति आचार्य। शास्त्रेण पर्युदासः इति कथं व्याख्यायते एभ्यः? शास्त्रेण अनधिकारित्व ज्ञापनमेव पर्युदासः। पर्युदासः नहीं, शास्त्र पर्युदासः अत्र किं समस्तं पदं वा शास्त्राणां वा पर्युदासः? शास्त्रेण इत्येव तृतीया शास्त्रकृतं पर्युदासं तत्र शास्त्र अनधिकारित्व ज्ञापनं तत्रैव। एतावता पूर्वपक्षः आसीत्। अग्रे सिद्धान्तितं यद् देवानाम् अस्त्येवाधिकारः। अद्यस्य विचारः भविष्यति। अच्छा, विवादः चेत् को आसीत् इतः श्रीकण्ठभाष्यं प्राञ्जलं वर्तते खलु शिवं मणिजे। श्रीकण्ठभाष्यं प्राञ्जलं वर्तते और अस्य अग्रे शिवार्कमणिदीपिकाकारे तत्र बहु तत्र शास्त्रगाम्भीर्यम् अत्यधिकं वर्तते। तो तदुपरि अपि बादरायणः संभवात् देवतानाम् अर्थित्व सामर्थ्यादि संभव असंभवौ संशयकोट्यौर्बीजम् इत्यभिप्रेत्य संशयं दर्शयति इह परमेश्वर उपासने देवानाम् अधिकारः संभवति न वा इति संशयः। विग्रहाभावः न तावत् देवतानां विग्रहे प्रत्यक्षादि प्रमाणम् अस्ति। न च देवतावत् देवतावाचि शब्दानां लौकिक वैदिक प्रयोगेषु स्त्री प्रत्यय तद्धित प्रकृतितया प्रातिपदिकत्वेन अर्थवत्वावश्यं भावात् तदसिद्धिः। देवतानां देवता स्त्रीलिंगः स्त्री लिंगिनः भवन्ति। स्त्री प्रत्यय तद्धित प्रकृतितयः प्रातिपदिकत्वेन अर्थवत्वा अवश्यं भावात् तत्सिद्धिः न भवति। प्रत्यक्षादि प्रमाणे सिद्धिर्न भवति। देवता पदं स्त्रीलिंगं स्त्री द्यौ दिवौ गसः किम् अमरकोशे विलिखितम्। यदि प्रत्यक्षत्वं न भवति तर्हि स्त्रीलिंगत्वं पुंलिंगत्वं वा कथं निर्णीयते? तेष्वादित्यादि विग्रहवाचिनाम् अश्विन्यादि नक्षत्रवाचिनाम् अन्येषां च केषाञ्चित् अचेतनैः गगन परिदृश्यमान ज्योतिर्मण्डलैः
रूप मंडल रूपैर अर्थैः अर्थवत्व संप्रतिपत्तेः वादित्य विग्रहवाचिनाम् अश्विन्यादि नक्षत्रवाचिनाम् अन्येषां च केषाञ्चित् गगन परिदृश्यमान ज्योतिर्मंडल रूपैः तत्र अग्निर्देवता वातो देव किम मंत्रम किम वर्तते जी भवि भट्ट जी अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता बसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। एवं एतेषां विग्रहे प्रत्यक्षादि प्रमाणं नास्ति विग्रहाभावात् तत्र पूर्वपक्षेण तत्र हेतुः किं दत्तं विग्रहाभावात् देवानाम् उपासनायाम् अधिकारः कर्मसु अधिकारः नास्ति यदा स्वयं स्वयं तत्र कर्मोपास्ति समुच्चय परत्वात् अस्य ग्रंथस्य ये कर्मस्वधिकृता तैव उपासनास्वपि अधिकृता ये ज्योतिष्टोमे अधिकृताः तैव संध्या तदंगत्वे तदंगभूते संध्यावंदनादौ अधिकृताः। तो एवं देवतानां विग्रहाभावात् अधिकारः नास्ति इति पूर्वपक्षः। तेषु आदित्यादिग्रहवत् गृहवाचिना वाचिन्यादि नक्षत्रवाचिनाम् अन्येषां च केषाञ्चित् अचेतैः न गगन परिदृश्यमान ज्योतिमंडल रूपैः अर्थवत्व संप्रतिपत्तेः। तो नक्षत्र ग्रह आदित्यादि ग्रहवाचिनां ये ज्वाजुल्यमानाः भास्वमाना आकाशादौ दृश्यन्ते तो तेनैव तेषां विग्रहवत्वं सावयवत्वं न सिद्ध्यति यतो हि तेषां कर्मसु उपासनभङ्ग्या उपासनायामपि अधिकारस्य नक्षत्र इष्टि याज्यानुवाक्यासु क्वापि क्वचित् इन्द्रो ज्येष्ठाम् अनुनक्षत्रमेति इत्यादौ ज्येष्ठादिनक्षत्राणाम् इन्द्रादिदेवताभेद निर्देशस्य नक्षत्रपदवाच्य लौकिक तेजो विशेष्य तेजो विशेषत्व देवता पदवाच्यात् लौकिक हविरुद्देश्यत्वात्मक रूप भेदेन उपपत्तेः। नक्षत्र इष्टि याज्ये किं भवति तत्र क्वापि क्वचित् इन्द्रो ज्येष्ठाम् अनुनक्षत्रमेति अर्थात इन्द्रः ज्येष्ठां नक्षत्रम् अन्वयति। अस्मिन् वाक्ये ज्येष्ठादिनक्षत्राणाम् इन्द्रादिदेवता भेद निर्देशस्य देवतानां ज्येष्ठादिनक्षत्र संबंधात् नक्षत्रपदवाच्य लौकिक तेजो विशेषत्व नक्षत्र इत्यस्य व्युत्पत्तिः ज्ञायते बॉबी भट्ट जी नक्षत्रम् नक्षरति इति नक्षत्र एवं जानति भिन्नं त्रायते नक्षत्रं गणा नक्षत्राणि भवन्ति ग्रहाः वा जी नक्षत्रा ये भवन्ति राशि पर्यायः भवति नक्षत्रात् राशि उत्पद्यते भगण इति तत्र भगणः भास्वमान तेजोरूपत्वात् जी ज्योतिर्मंडल रूपैः अर्थवत्व संप्रतिपत्ते नक्षत्रेष्टि याज्यानुवाक्यासु वाक्येषु अनुवाक्यासु ज्येष्ठादिनक्षत्राणाम् इन्द्रदेवता भेद निर्देशः वर्तते। नक्षत्रपदवाच्य लौकिक तेजो विशेषत्व देवता पदवाच्य अलौकिक हवि उद्देश्यत्व आत्मक रूप भेदेन उपपत्तेः। नक्षत्रपदवाच्य लौकिक तेजो विशेषत्व देवता पदवाच्यानाम् अलौकिक हविरुद्देश्यत्वात्मक रूप भेदेन उपपत्तेः। अलौकिक तेजो विशेष देवतानां लौकिक हवि इत्यादिभ्यः संबंधः न भवति। अलौकिक तेजो विशेषत्व देवता पदवाच्य अलौकिक हविरुद्देश्यत्वात्
उद्देशात्मक रूप भेदेनैव तत्र उपपत्तिर्भवति। सोऽयं गकारः, सोऽयं गकार इति प्रत्यभिज्ञालंबित सर्वविध गकार भेदानुसारेण द्वावेतौ गकारो तारेण मंदो अभिभूतः तारान मंदो अन्य इत्यादि भेद प्रत्ययानाम् औपाधिक रूप भेद विषयत्वस्य अंगीकृतत्वेन तद्वदिहापि संभवः। तत्र देवतानां यथा वेदे सोऽयं गकारः ये प्रत्यभिज्ञा भवति। सोऽयं गकारः अस्माभिः वेदपाठिभिः यः गकारः उच्चार्यते गणानां इत्यादिषु स गकारः आदौ हिरण्यगर्भेण ब्रह्मणा यः गकारः उच्चारितः स एव गकारः इदानीं वेदाध्यायिभिः उच्चार्यते। यदि यन्नैवं तर्हि वेदेषु किं भविष्यति? अनित्यत्वप्रसङ्गः स्यात्। एतद्व्यतिरिक्तः कश्चित् गकारः सोऽयं गकार इति प्रतिभिज्ञा लंबित सर्वविध गकार भेदानुसारेण द्वावेतौ गकारौ तारेण मंदो विभूतः। तो द्विप्रकारः गकारः यदानीम् उच्चार्येते तारेण मंदो मंदः गकारः तारेण गकारेण अभिभूयते और तारान मंदो अन्यः। तो तारात् उच्चैः यः तारस्वरेण मंद्रस्वरेण यः मंदस्वरेण यः गकारः उच्चार्यते यश्च तारस्वरेण यः उच्चार्यते तार मंद इत्यादि भेद प्रत्ययानाम् औपाधिक रूप भेद विषयत्वस्य अंगीकृतत्वेन तत्र तार मंद्र इत्युपाधि भेदेन एकस्यैव गकारस्य भिन्नतया उच्चार्यमाणस्य द्वित्वं न यथा न भवति। एक एव गकारः भवति। तारात् मंदो ये तत्र हिरण्यगर्भेण यः गकारो चेति प्रसंगवशात् तस्माभिः प्रोक्तम्। अत्र तु तारस्वरेण उच्चार्यमाणः तेन मंदस्वरेण उच्चार्यमाणः गकारः अभिभूयते। मंदस्वरेण मंदः तारः तारेण तारस्वरेण उच्चारितेन गकारेण तत्र किं भवति? अभिभूयते। तो तत्र अनौपाधिक रूप भेद विषयत्वं तारमंद्र उपाधिवर्ज्यः यः गकारः स एक एव भवति सोऽयं गकारः। तद्वदिहापि संभवति। यह नाम विग्रहवत्वात्। विग्रहवत्व प्रसंगेपि एवमेव संभवति। अन्येषां च लोकवेद प्रसिद्ध देवतावाचि पदानां नक्षत्र युक्त ज्योतिर्मंडलत्वे मंडलगत्वे क्वचित नक्षत्रे इंद्रादि पदवर्तन संभवात्। तो एवं तत्र इंद्रः किं करोति? इंद्रः ज्येष्ठाम् अनुनक्षत्रमेति। इंद्रः ज्येष्ठां नक्षत्रम् अनुमेति नक्षत्रम् एति अनुवेति पश्चात् तं प्राप्नोति तं प्रति गच्छति। एवमेव तस्य यः अपि तत्र संभवात् अन्येषां लोकवेद तत्र लोकवेद क्वचित् नक्षत्रे इंद्रादिपद वर्तन संभवात्। इंद्राण्यादि शब्दानां नक्षत्र विशेषवाचितया पुं विशेष युक्त स्त्रीवाचित्वा भावेपि हिमानी यवानी शब्दवत् स्त्री प्रत्ययान्तः ये अस्मिन् हिमानी इत्यस्मिन् किम् आनुकागमः भवति। हिमानी आनुक् हेम अरण्य ये दीर्घं सूत्रं वर्तते आनुकागम इंद्र तत्र हिमानी यवानी इति शब्दवत् स्त्री प्रत्ययान्तः तु संभवात् पृथिव्यापो अग्निर्वायु अंतरिक्षं विद्युदोषधयो वनस्पतयः पुष्पाणि फलानि अहोरात्रौ प्राची प्रतीची मनश्चित्तम इत्यादि कर्म विशेष विनियुक्त देवतावाची पदानां लोकवेद प्रसिद्ध्यनुसारेण प्रसिद्धेषु मृदादिषु इव वृत्तेश्च। ये स्पष्टं न भवति रामचंद्र महाभागा भवता किमपि समाधेयम्? आचार्य भवद्भिरुच्यते एव तत्र सोऽयं गकारः इति तत्र अस्माभिः तु तत्र साजात्येन सोऽयं गकारः इति प्रत्यभिज्ञा क्रियते। किन्तु ये तत्र वर्णानां नित्यत्वम् अङ्गीकुर्वन्ति मीमांसकाः
ते केवलं ध्वनिभेदेनैव तेषां भेदम् अङ्गीकुर्वन्ति वस्तुतः यथा भवद्भिरुक्तं यत् यः पूर्वमुक्तं स एव इदानीमपि अस्ति ऐक्यमस्ति इति। तत्र विग्रहाणामपि तादृशोपाधिभेदेन भेदवत्वेपि ऐक्यं सम्भवत्येव। तत्र प्रसङ्गः वर्तते इन्द्राण्यादिशब्दानां नक्षत्रविशेषवाचितया। यतु इन्द्रः इन्द्रो ज्येष्ठाम् अनुनक्षत्रमेति तद्वत् एकैकस्य देवतायाः कश्चित् नक्षत्रविशेषः भवति। तो इन्द्राण्यादिशब्द नक्षत्रयुक्तज्योतिर्मण्डले क्वचित् कश्चित् नक्षत्रे इन्दादिपदवर्तनसम्भवात्। इन्द्राण्यादिशब्दानां नक्षत्रविशेषवाचितया पुंविशेषयुक्तस्त्रीवाचित्वा भावेपि। तो इन्द्राण्यादिशब्दानां तत्र पुंविशेषयुक्तस्त्रीवाचित्वं यद्यपि न भवति, यथा हिमानी यवानी, तत्र हिमानी इत्यस्य अत्र स्त्रीवाचित्वं न भवति। हिमानी रुद्राणी यवानी इत्यादि शब्दानां यवनानी और यवानी, हिमानी यवानी शब्दवत् स्त्री प्रत्ययान्तत्व संभवात्। तो यथा हिमानी यवानी इत्यादिषु स्त्री प्रत्ययः संभवति, एवमेव इंद्राणी इत्यादि शब्दानामपि नक्षत्रवाचितया पुंविशेषयुक्त स्त्रीवाचित्वा भावेपि एतेषां स्त्री प्रत्ययान्तत्वं संभवति। पृथिव्यापो अग्निः वायुरन्तरिक्ष इत्यादीनां कर्म विशेषविनियुक्त देवता वाचिपदानां लोकवेद प्रसिद्ध्यनुसारेण प्रसिद्धेषु मृदादिषु इव वृत्तेश्च। अत्र कश्चित् स्पष्टं नास्ति। तत्र भूतपदार्थेषु देववाचित्वं दिवक्रीडायां तत्र दिवधातोः बहुवर्थकत्वात् तत्र नक्षत्रादिष्वपि तत्र तारागणेष्वपि तत्र शब्दानां प्रयोगः कर्तुं शक्यते। तत्र मूलतात्पर्यं कुत्र अस्ति, किमर्थमत्र इति चोद्यते, स्पष्टं भविष्यति अग्रे। लोक वेद प्रसिद्ध्यनुसारेण प्रसिद्धेषु मृदादिषु इव वृत्तेश्च। यथा मृदादिषु मृत्तिका मृदादिषु इव यस्य वृत्तिर्भवति, एवं लौकिक वैदिक प्रसिद्ध्या अनुसारेण देवतावाचिपदानामपि तत्र किं भवति, स्त्री प्रत्ययान्तरत्वादीनां संभवः भवति। मृत् इति मृद् पुंलिङ्गं भवति, स्त्रीलिङ्गं भवति। मृद् इति तु मध्ये स्त्रीलिङ्गत्व एव स्यात् आचार्य। मृदा तृतीया मृदा भवति। एवं तस्माद् आदित्यादि पद सामर्थ्यात् न विग्रहादिमत् देवता सिद्धिः। पूर्वपक्षेण देवतानां विग्रहादि अभावात् कर्मोपास्ति सामर्थ्याभावः, तेन एतेषाम् उपासनायां कर्मसु वा अधिकारः न भवति इति पूर्वपक्षेण सारितम्। नापि यागविधीनां यजदेवपूजायाम् इति स्मरणेन देवताराधनरूपत्वात् देवताराधनानां च राजाराधनवत् आराधनप्रसन्नाराधनीय देयसकलार्थत्वनियमात् तत्सिद्धिः तन्नियमाभावात्। यागविधीनां यजदेवपूजायाम् इति स्मरणेन यज धातोः देवपूजा इत्यर्थः भवति। देवताराधनरूपत्वात् देवताराधना राजाराधनवत् आराधन प्रसन्न आराधनीय देय सकलार्थत्व नियमात् तत्सिद्धिः। तो तन्नियमः अत्र न भवति। राज्ञशिवस्तत्पादुकादयश्च राजभृत्यैरुपचरितोपचारेण पूज्यन्ते। ज्योतिष्टोमे सोमलतापयो अन्न निवेदनेन पूज्यते। शिवपूजायां पूजोपकरणादो गन्धपुष्पादिभिः पूज्यन्ते। नहि तेषां फलदातृत्वम् अस्ति। ये यथा केषाञ्चित् पुष्पादीनां यत्किञ्च चन्दनादिकं यत्किमपि शिवाय समर्प्यते, आदौ तस्य पूजनं भवति।
आरार्तिक्यप्रसङ्गे धूपादिप्रसङ्गे तु भवत्येव, किन्तु यत्किमपि शिवाय ये यानि उपचाराणि समर्प्यन्ते तेषाम् उपचाराणामपि पूजनं भवति। तेषाम् उपचाराणां गन्धपुष्पादिभिः पूजनेन एव तेषां फलदातृत्वं न भवति। अर्थात् ईश्वराज्यस्थानीयः ईश्वरस्य राजाराधनवत् प्रसन्ने शिवे प्रसन्ने राजसु यथा देयसकलार्थत्वनियमः सकलार्थान् दातुं शक्नुवन्ति, एवमेव अनेनैव तत्सिद्धिर्भवति। तादृशः नियमः अत्र न लगति। यदि राजा शिवः तत्पादुकादयश्च राजभृत्यैः उपचितो उपचारेण पूज्यन्ते। ज्योतिष्ठो में सोमलता पयोन्ननिवेदनेन पूज्यते। आदौ सोमलतायाः पूजनं भवति, तदनन्तरं तत्र सोमलतायाः यत्र किं ग्रावस्तुतः ग्राव यस्मिन् ये किं भवति, ये पेषणी सदृशं कश्चित् भवति ग्रावः पाषाणशकलः, तस्यापि पूजनं भवति। यस्मिन् निधाय तत्र अधिशमनं क्रियते सोमस्य, तस्यापि पूजनं भवति। एवमेव राजादीनाम् एव पूजा तेषां च फलदातृत्वम् अस्ति इति नास्ति नियमः। तद्वत् तेषां फलदातृत्वं न भवति। यदग्रावाणः सोमसुतो मयो भव सदशृणा शृणुतं धिष्ण्या युवं तत् ग्रावस्तुतौ ग्रावस्तुति ग्रावपूजायाः कश्चित् फलं नास्ति। स्तुतेन अभिष्टुतेन ग्रावादिभ्यः अभिषुते सोमे सोमस्य होमादीनां फलं भवति। एवमेव राजभृत्यैः उपचरितः उपचारेण राज्ञः शिववत् राजानः तस्य शिववत् शिवपूजकायाश्च पूजनं भवति। ज्योतिष्ठो में यथा अन्न निवेदनेन सोमलता पूज्यते, एवं शिवपूजायां पूजोपगन्धाक्षत पुष्प धूप दीप नैवेद्यादीनां पृथक पृथक पूजा भवति। तो न हि तेषां फलदातृत्वं राजकुमारादीनाम् उपचारो राजादीनामेव पूजा तेषां च फलदातृत्वम् अस्ति इति नास्ति नियमविरोधः इति। यदि न हि तेषां फलदातृत्वम् अस्ति, यैः उपचारादीनां यत् पूजनं भवति तेषां स्वातन्त्र्येण फलदातृत्वं नास्ति, तस्य कश्चित् साफल्यं नास्ति। न हि तेषां फलदातृत्वम् अस्ति। यदि एवं कश्चित् आक्षेपेत राजकुमारादीनाम् उपचारो राजादीनाम् एव पूजा तेषां च फलदातृत्वम् अस्ति, तो राजकुमारादीनाम् उपचारो राज्ञामेव आपाततः पूजनं भवति राजकुमारादीनां। तो एवं स्यात् चेत् नास्ति नियमविरोधः। तो पुरा यत् नायं नियमः यत् देवताराधनरूपत्वात् देवताराधनानां च राजाराधनवत् आराधन प्रसन्न आराधनीय देयसकलार्थत्वनियमः यथा वर्तते, तस्य नियमस्य अत्र विरोधः न क्वापि विरोधः आयाति। राजादीनामेव पूजा तेषां च फलदातृ। त्वमरो भजन राम को पाय जन्म जन्म के दुख विसराव। हनुमतः स्तुत्यां वर्तते यत् हनुमतः स्तुतिः भगवतः हनुमतः स्तुत्या भगवान् रामचन्द्रः प्रसीदति। तेन च दुःखादि विस्मारकत्वफलं यथा भगवतः रामस्य आराधनया भवति, एवमेव हनुमतः आराधनया अपि। यतो हि हनुमदाराधना भगवतः रामस्य आराधनातः पृथक् नास्ति। तो नास्ति नियमविरोधः इति। तदा क्रतुषु देवानां विज्या तत्तद्वर्णाश्रमाचारादिरूपाज्ञा प्रवर्तकस्य परमेश्वरस्य यैव पूजा तस्य च फलदातृत्वम् अस्ति इति नास्माकम् अपि नियमविरोधः।
अस्माकं यद् नियमितं परमेश्वर तत्र वर्णाश्रम आचारादि रूप परमेश्वरस्य आज्ञायाः प्रवर्तनम् अपि परमेश्वरस्य एव उपचारः, परमेश्वरस्य एव पूजा भवति, तस्य च फलदातृत्वं भवति इति अस्माकं कश्चित् नियमविरोधः अत्र पुरा यद् नियमितं नियमस्तु राजाराधनवत् आराधन प्रसन्नाराधनीयदेय सकलार्थत्व नियमः। अत्रापि इहापि तस्य नियमस्य अत्रापि नियमविरोधः नास्ति। यदा तदा क्रतुषु देवानाम् इज्या तद्वर्णाश्रम रूप आज्ञाप्रवर्तकस्य परमेश्वरस्य एव पूजा तस्य फलदातृत्वम् अस्ति। नास्माकम् अपि नियमविरोधः। अवश्यं च पितृमातृ गुरु भर्तृ अतिथि वित्त जाति वयः कर्म विद्या वृद्धादि पूजासु दर्शपूर्णमासेष्टाः दर्शपूर्णमासादि शब्दित अग्न्यादि दैवत्यैक याग विकारेषु सौर्यादिषु अनतिदेश्यत्वेन च स्वीकृतयोः पार्वण होम अश्वमेधे मेध्यस्य अश्व गुणक्रियात् गानि उद्दिश्य गुणक्रियादगानि उद्दृश्य कृष्णाय स्वाहा श्वेताय स्वाहा यन्मे इति तस्मै स्वाहा यत् सकृत करोति तस्मै स्वाहा अद्भ्य स्वाहा धनुभ्यां स्वाहा। ये अश्वमेध यज्ञे मेध्यस्य अश्वस्य अवयवानाम् आहुतीनाम् आहुति येषां एभ्यः मन्त्रेभ्यः आहूतयः भिन्नानाम् अङ्गानाम् आहूतयः प्रास्यन्ते। तत्र अवदानखण्डम् अस्य अवदानखण्डे अस्य विस्तरः वर्तते। तो धनुभ्यां स्वाहा इत्यादि मन्त्रे क्रियमाणेषु होमेषु सामगानाम् उद्वाह कर्मणि उदुह्यमानां कन्याम् उद्दिश्य रेखासन्धिषु पक्ष्मसु इत्यादि मंत्रैः क्रियमाणेषु होमेषु तिर्यगजन्मगतान् अपि मृतान् उद्दिश्य क्रियमाणेषु श्राद्धेषु कल्पावसानम् उद्दिश्य भावी कल्पभोग्य फलभोगादिषु च तथैव गतिराश्रयणीया नान्या गतिः इति। अत्र एकः तु अश्वमेधस्य अश्वस्य गुणक्रियात् क्रियादगानि उद्दिश्य कृष्णाय स्वाहा श्वेताय स्वाहा इति मंत्राणाम् एभ्यः मंत्रैः होमेषु अपि एवमेव नियमः। सामगानां सामवेदीयानां विवाहेषु उदुह्यमानां कन्याम् उद्दिश्य रेखासन्धिषु पक्ष्मसु इत्यादि मंत्रैः। तत्र रेखा यत्र मंडलादिकं यत्र निर्मितं वेदी इत्यादिषु पक्ष्मसु इत्यादि मंत्रैः क्रियमाणेषु होमेषु तिर्यग जन्मगतान् मृतान् उद्दिश्य तत्र श्राद्धकल्पेपि ये तिर्यग योनौ यद्वा तिर्यग स्थावरादि योनौ प्राप्ताः ये मृताः प्रेताः तेषाम् उद्दिश्य अपि यत् श्राद्धादिकं क्रियते कल्पावसानम् उद्दिश्य भावी भोग्य फलयोगादिषु च येषैव गतिराश्रयणीया नान्या गतिः अस्ति। तो अयमेव नियमः तत्रापि सम्यक् लगति। एवं वक्तव्यं यत् कर्माङ्गभूतैः यथा शिवोपचारौ यद् गन्धाक्षतपुष्पधूपदीपादीनाम् अपि पूजनं पृथक् फलाय न भवति इति न वक्तव्यम्। एवमेव सामगानां विवाहेषु यथा तत्र द्वित्रिः उदाहरणेभ्यः अत्र प्रतिपादितं एषा एव गतिराश्रयणीया नान्या गतिरिति तस्मात् न यागविधि सामर्थ्यात् विग्रहवत् देवता सिद्धिः। तो विग्रहवत्वं भवति अनधिकारत्वं पूर्वपक्षेण देवतानाम् अनधिकारत्वं एवं सामर्थ्याभावात् अनधिकारित्वं प्रतिपादितं। सामर्थ्याभावे हेतुः निरवयत् देहाभावात्। तो विग्रहवत्वाभावात् देवतानाम् अनधिकारः। तो तस्मात् न यागविधि सामर्थ्यात् विग्रहवत्
देवता सिद्धिः। तो देवतानां विग्रहवत्वमेव अत्र न सिद्ध्यति, नापि यदाग्नेयो अष्टाकपालान् निर्वपति इत्यादिवत् इत्यादिषु अग्न्यादीनां भोज्येन पुरादाशादिना सम्बन्धो योग्यतया भोक्तृमेव भोक्तृत्वे च तदुपपादको विग्रह स्वीकर्तव्यः इत्येवं द्रव्यदेवतादि सम्बन्ध सामर्थ्यात् तत्सिद्धिर्भवति। अर्थात द्रव्य देवतादि संबंध सामर्थ्यात् अपि देवतानां विग्रहवत्वं न सिद्ध्यति। एतावता पूर्वपक्षः। भोज्य भोक्तृभाव रूप संबंधस्य पुरुषेण अनुष्ठातुम् अशक्यस्य विधिगोचरत्वात्। भोज्य भोक्त भाव भोक्तृ भोज्य भोक्तृभाव रूप संबंधः पुरुषेण अत्र पुरुषेण अनुष्ठातुम् अशक्यस्य विधिगोचरत्वात्। अत्र कश्चित् विधेः अत्र विधिगम्यः न भवति। भोज्य भोक्तृभोग्य भावरूप संबंधः यत्र पुरुषेण तत्र पुरुष व्यापार तंत्राधीनं न भवति। यथाविधि तद्देवता वाचिशब्दोच्चारण पूर्वक त्याग विषयत्वस्य रूपस्य तयोः परंपरा संबंधस्यैव विधेयत्वात् शब्दोच्चारणेनैव पुरुषेण अनुष्ठातुं शक्यस्य विधिअर्हत्वात्। तद्विपरीतेन यथाविधि तद्देवतावाची शब्दस्य उच्चारण पूर्वकं यद् वन्यादौ आहुतयः प्रास्यन्ते तत्र तयोः परस्पर असम्बन्धस्यैव विधेयत्वात्। त्याग विषयस्वरूपस्य विधेयत्वात् शब्दोच्चारणेनैव पुरुषेण अनुष्ठातुं शक्यस्य विधिअर्हत्वात्। तो तत्र एवं वषडिन्द्राय एवं ब्रूयात् तो तद् विधि अर्हत्वं भवति पुरुषेण पुरुष व्यापार तंत्रत्वं भवति पुरुषेण तदनुष्ठातुं शक्यते। किन्तु यत्र भोक्तृभोग्य भावरूप संबंधः तस्य विधि गोचरत्वं न भवति, यतो हि पुरुषेण अनुष्ठातुं न शक्यते, अतएव तत्र विधि गोचरत्वं तस्य न भवति। स्पष्टं भवति भवति जी स्वामी जी। अतएव अग्न्यादि याग कालेपि कालेषु अग्न्यादि शब्द पर्याया न उच्चार्यन्ते। अन्यथा उद्देश्य देवता स्मृति मात्रार्थत्वे कदाचिद इच्छया पर्याया अपि प्रयुञ्जेरन्। तत्र अन्यथा उद्देश्य देवता स्मृति मात्रार्थे तत्र इंद्राय वषडिन्द्राय एवं मयोक्तम्। इंद्राणां पर्यायः बिडौजा पाकशासनः तुराषाट् किं किं भवति वार्द्रगना। तो एतेषां पर्यायम् उच्चार्य यदि आहुतयः दीयन्ते तत् तत्र शास्त्रसम्मतं नास्ति। तो अन्यथा उद्देश्य देवता स्मृति मात्रार्थत्वे कदाचित् इच्छया पर्याया अपि प्रयुञ्जेरन्। यतो हि तत् न भवति। यदि उच्येत विधिउपात्त देवतावाचि शब्दस्य बुद्धिसन्निहितस्य अत्यागे कारणाभावात् सैव यागकाले प्रयुज्यत इति। तथापि अग्नये पावकाय पुरोडाशम इत्यादि विधि विहित यागानुष्ठाने द्वयोरग्निवाचक पदयोः प्रयोगो न स्यात्। यतो हि एवं भवति अतएव यन्नैवं तन्नैवम् एकेन अपि अर्थस्मृति सिद्धेश्च। अतो विधवाक्यात् तत्र पावकाय अग्नये पावकाय पुरोडाशम अस्मिन् वाक्ये उभयोः प्रयोगः न स्यात् यदि पर्याया अपि प्रयुञ्जेरन्। अतो विधिवाक्यस्य श्रुत यावत् देवतावाचि शब्दोच्चारण विधिबलात् एव न नियमो निर्बाह्यः। तस्मात् न द्रव्य देवता संबंध विधि सामर्थ्यात् विग्रहवत् देवता स्थितिः। द्वितीया युक्तिः अत्र दीयते देवतानां विग्रहवत्व निरसने। यतो हि देवतानां सामर्थ्यात् विग्रहवत् देवता सिद्धिः न भवति, नापि प्रगीत मंत्र साध्य गुणवचन रूप स्तोत्र शस्त्र विधि सामर्थ्यात् तत्सिद्धिः विग्रहवत् देवता सिद्धिः। न हि गुणवचनम देवतानां राज्ञाम्यवाराधन रूपम। ये यत्र रामचंद्र महाभागा
ये सांप्रतिकानाम् आर्यसमाजीनां परितोषाय भव्या युक्तया दीयन्ते। एवम् आचार्य। तदानीं यद्यपि तेषां न आसीत् कश्चित् तेषां कदापि न आसीत्, पूर्वपक्षतया सर्वं वेदे प्रतिष्ठितमस्ति आचार्य। किन्तु स्वबुद्ध्या एव परिकल्प्य अप्पय्यदीक्षितेन देवतानां निरवयत्वं विग्रहवत्वाभावात् विग्रहवत्वम् एव निषिध्य एतेषाम् अधिकारः क्रियते देवतानां, किन्तु सिद्धान्ते अस्ति एव। न हि गुणवचनं देवतानां राज्ञामेव आराधनरूपम्। येन आराध्यमानानां देवतानां राज्ञामेव फलदातृत्वं कल्पनीयम् इति तदर्थं विग्रहवत्वम् अपि कल्पनीयं स्यात्। यदि गुणवचने राज्ञामेव आराधनरूपं तत्र राज्ञानां प्रायशः व्यूढोरस्कः किं भवति, पीनायत्तबाहु व्यूढोरस्कः किरीटी अंगदी देवदत्तः एवमेव गुणानां गुणवचनं भवति। देवतानाम् एवमेव गुणवचनं भवति। यथा राज्ञानाम् आराध्यमानानां गुणवचनं भवति एवमेव आराधनरूप आराध्यमानानां देवतानां राज्ञामेव फलदातृत्वं न कल्पनीयं, तदर्थं विग्रहवत्वम् अपि कल्पनीयं स्यात् इति न अचेतनत्वेपि हि सोमलताया बहिष्पवमानस्तोत्रे तदभिशव साधनाग्रावणां ग्रावस्तुतिरुपरज्यते। तो सोमलतायाः तत्र अचेतनत्वेपि बहिष्पवमानस्तोत्रे तदपि अभिशवण अभिशवसाधना ग्रावणां ग्रावस्तुतिरुपलभ्यते। तदेव ग्रावस्तुतः भवति। किञ्च द्वादशाहि प्रजापतिं परिवन्दति इति विधानात् अंकुशा वा अयं प्रजापतिः अकुशलो वा अयं प्रजापतिः यो दंशमशकान् ससृजे यः स्तेनान् इत्यादि प्रजापति परिवादान् अधीयते। अकुशलो वा अयं प्रजापतिः तन्न तत्प्रीत्यर्थं किन्तु अधिष्ठार्थम् इत्येव उपपादनीयम्। एवमेव स्तुतशस्त्रादि मानस्य अधिष्ठार्थत्वोपपत्तौ कः प्रीत्यर्थतायामाग्रहः। नापि हविप्रदानसमये हविरुद्देश्य भूतदेवता वाहन तद्ध्यानयोः दृष्टप्रयोजनभूतहविस्वीकारणार्थस्तस्य कल्पनीयत्वेन तदावाहनध्यानविधि सामर्थ्यात् विग्रहवत्वदेवता सिद्धिः। विहितस्थलेषु आवाहनीयादिषु प्रक्षिप्तानां हविषां तत्रैव दर्शनेन पितॄनुद्दिश्य त्यक्तानां हविषां निमन्त्रितब्राह्मण भुज्यमानत्वदर्शनेन परियग्निकरणान्तोत्सृष्टपात्नीवतादि पशूनां यथा पूर्वम् अविकलावस्थादर्शनेन वा हवींषि देवताः स्वीकुर्वन्ति इति कल्पना योगात्। एवं ऐन्द्रमेकादशकपालं निर्वपेत् मारुतं सप्तकपालम् इति विहितायाम् इष्टौ इन्द्रस्य अवद्यन् ब्रूयाद इंद्राय अनुब्रूहीति आश्राव्य ब्रूयात् मरुतो यजेत इति मरुतस्य अवद्यन् ब्रूयान् मरुत्भ्यो अनुब्रूहीति आश्राव्य ब्रूयादिन्द्रं यजेत आहूत्य देवतायै द्रव्या अप्रदानस्य अनाहूत देवतायै तत्प्रदानस्य कर्तव्यतया श्रूयमाणत्वात् हविप्रक्षेपण समय देवतावान तद्ध्यान तदुद्देश्यानां बृहत् स्तोत्रादिषु समुद्र निधनादिवत् दृष्टार्थत्वस्यैव अभ्युपगन्तव्यत्वात् अतः प्रमाणाभावेन देवानां विग्रहाभावात् पटुदेहेन्द्रियादिमत्वरूपम् उपासना सामर्थ्यं नास्ति इति भावः। एतावता पूर्वपक्षः। ननु आदित्यादिपदानाम् अर्थवत्ववश्यं भावात् तदर्थानामेव कर्मसु देवतात्व अवश्यं भावात् च सन्ति तावत् देवाः इति निर्विवादम्।
ते चेतना वा इत्यत्रैव विवादः सोऽपि निरवकाशः। इंद्राणां देवतानाम् इंद्रोवृत्ताय इत्यर्थवादैः इंद्रोवृत्ताय वज्रम इंद्रो वज्राय वज्रम उदयच्छत इत्यादि मंत्रैश्च तेषां चेतनत्व सविग्रहत्व च सिद्धेरित्याशंक्यते। इंद्रो वज्राय विधेयस्तावकतया अर्थवादानां प्रयोगान्तरानुष्ठेयार्थ स्मारकानां स्मारकतया मंत्राणां च विध्येकवाक्यतापन्नानां देवता विग्रहादौ तात्पर्याभावेन न तैः तत्सिद्धिरिति परिहरति विध्येकवाक्यता इति। विध्येकवाक्यता इति स्यादेतत् तेषां विध्येकवाक्यत्वे अपि अवान्तर संसर्ग प्रतीतिः तावत् अस्त्येव। अत एव जैमिनिनापि अविशिष्टस्तु वाक्यार्थः अर्थैकत्वाद् एकं वाक्यम् इत्यादि सूत्रैः मंत्राणां वाक्यार्थवत्वं दर्शितं प्रतिपादितं। तद् विरोधिनश्च शास्त्रादयो मंत्राधिकरणे परिहृताः। अपरिपूर्णेषु मंत्रवाक्येषु प्रतीत्युत उपपादकौ चानुषंगाध्याहारौ अनुषंगो वाक्य समाप्तिः व्यवायाद् नापयुज्यत इति सूत्राभ्यां दर्शितौ। अस्य अनयोः विचारश्व भविष्यते। त्वेतावता निरवयवत्वात् विग्रहवत्वाभावात् देवादीनां किम उपासना कर्मसु उपासना भंग्या उपासनासु च अनधिकारः इति पूर्वपक्षः प्रतिपाद्यते। अस्मिन् किं सावशेषः पूर्वपक्षस्य कश्चित् अग्रेपि वक्ष्यति पूर्वपक्षः। तदनन्तरम् एकमुष्टम् एव येषां निराकरणं भविष्यति। और सिद्धान्ते तु अस्त्येव देवादीनां कर्मस्वधिकारः। यज्ञेन यज्ञमयजन्त देवाः यज्ञेन किं वदति जी भोवि भट्ट जी? यज्ञेन यज्ञमयजन्त देवास्तान् धर्मान् प्रथमान्या सन्नाते अनाकं महिमान् सचन्तस्रपूर्वे साध्याः सन्ति देवाः। यदि देवेषु असत्सु देवानां यदि अनधिकार्यत्वं कर्मसु अनधिकार्यत्वं तो ते यज्ञेन यज्ञं कथम् अयजन्त? श्वः अस्य विचारः भविष्यति। ओम नमो अहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावभासे। प्रणम्यन्ते स्वामी चरणं। प्रणम्यन्ते स्वामी चरणं। नारायण आचार्य चरण कम श्रीरामसलाई महाभागा कुशलिनः सन्ति देहल्यां सम्प्राप्ता किम्? इदानीं पंचतालिकायां प्राप्स्यामि सम्पद। अश्रवन् अच्छा नारायण नारायण